आम्, आम्। विभावना विनापि स्यात् कारणं कार्ये जन्म चेत् एतत् सर्वम् अतीव वर्तते। एतत् सर्वम् अतीव सुलभं विभावनालङ्कारः। परन्तु विभावनालङ्कारमध्ये बहवः प्रभेदाः सन्ति। साक्षात् 6 प्रभेदाः सन्ति विभावनालङ्कारमध्ये। विभावना विनापि स्यात् कारणं कार्यजन्म चेत् अप्यलाक्षारसासिक्तं रक्तं त्वच्चरणद्वयम् इति उक्तम्। विभावनालङ्कारः कुत्र भवति? कारणं विनापि, अर्थात् लोके यस्य कार्यस्य लोके इदं कारणम् इति प्रसिद्धं वर्तते। कस्यचित् कार्यस्य इदं कारणम् इति प्रसिद्धं वर्तते। परन्तु तत्कारणं विनापि यदि कार्यस्य उत्पत्तिः भवति इति वर्ण्यते तत्र विभावनालङ्कारः। अतीव सुलभं। तदेव उच्यते कारणं विनापि कार्यजन्म चेत् कारणं नास्ति किन्तु कार्यं समुत्पन्नम् इति यदि वर्णनं क्रियते तर्हि तत्र विभावनालङ्कारः। परन्तु पुनः एकवारं वदामि, सर्वत्र एतत् चिन्तनीयं। किं चिन्तनीयम्? इदानीं कारणं विना कार्यस्य उत्पत्तिः यदि उपवर्ण्यते तर्हि विभावनालङ्कारः। परन्तु तादृशवर्णनेन अस्माकं सहृदयानां मनसि आनन्दः भवेत्। तादृशवर्णनं करणीयं। तद्विहाय घटं प्रति किं कारणं? दण्डः कारणं। घटं प्रति दण्डः कारणम् इति तर्कशास्त्रे उच्यते। अत्र दण्डो नास्ति, घटः समुत्पन्नः इति यदि उच्यते तर्हि विभावनालङ्कारः इति न भवति। परन्तु यादृशवर्णनेन सहृदयानां मनसि आनन्दः भवति, आनन्दः उत्पद्यते, स एव अलङ्कारः भवति। अतः अत्र पश्यतु, समीचीनतया लिख्यते। अप्यलाक्षारसासिक्तं रक्तं त्वच्चरणद्वयम्। अर्थात् हे कान्ते, सः प्रियकरः प्रियतमः वदति, हे कान्ते, तव चरणद्वयं लाक्षारसलेपनं विनापि रक्तं लोहितं जातम्। अप्यलाक्षारसासिक्तं, लाक्षारसस्य लेपनेन विनापि तव चरणद्वयं रक्तं संजातम् इति उक्तम्। यदि पादयोः लाक्षारसः इति वर्तते, लाक्षारसस्य लेपनेन किं भवति? पूर्णपादः रेड् भवति, रक्तवर्णयुक्तः भवति। परन्तु अयं कविः इदानीं वदति, हे कान्ते, लाक्षारसस्य लेपनेन विनापि तव चरणद्वयम् अत्यन्तं रक्तवर्णयुक्तं वर्तते इति उपवर्ण्यते। अतः अत्र कारणं विनापि कार्यस्य जन्म अत्र अभूत् इति दृष्ट्या विभावनालङ्कारः। कथम्? एवं चेत् सर्वत्रापि सर्वाभिः सुन्दरीभिः किं क्रियते? पादयोः लाक्षारसस्य लेपनं क्रियते। तेन यद्यपि रक्तवर्णं भवति, परन्तु अत्र या उपवर्णिता सुन्दरी वर्तते तस्याः अतीव सा रक्तवर्णा एव आसीत्। अतः विनापि लाक्षारसस्य लेपनेन विनापि तस्याः चरणद्वयं रक्तं संजातम् इति अत्र युवत्याः, कान्तायाः, प्रियतमायाः सौन्दर्यवर्णने तात्पर्यम्। अतः अत्र विभावनालङ्कारः वर्तते। चरणयोः लौहित्यस्य प्रसिद्धलाक्षारसलेपनरूप कारण अभावेपि
अत्र उत्पत्तिवर्णनात् विभावनालङ्कारः। लौहित्यस्य अर्थात् रक्तवर्णस्य स्वाभाविकत्वात् विरोधपरिहारः कथं क्रियते? एवं चेत् कथं रक्तवर्णत्वं तत्र आगतम् इति चेत् इयं सुन्दरी स्वाभाविकरूपेण अत्यन्तं रक्तवर्णा वर्तते, अतः तत्पादयोः रक्तवर्णत्वं सहजतया सिद्धम् इति विरोधस्य परिहारः भवति। Where the effect is described to have been produced without the well-known cause, without mentioning the well-known cause, where the effect is described, the figure of speech is Vibhavana Alankara. There is a contradiction here which has to be explained by the inference of some other cause. Vibhavyate karanantaram yasyam iti vibhavana. Natamo vibhavyate karanantaram yasyam iti vibhavana. The pair of your feet is red, even though it is not painted with the red lac. Now, this is the example. Here, the feet are said to be red even without the well-known cause of redness, painting with the red lac. The apparent contradiction has to be explained away by the natural redness of the feet here. अतः अत्र एवमुच्यते अप्यलाक्षारसासिक्तं रक्तं त्वच्चरणद्वयम् इति अत्र कारणेन विनापि कार्यस्य उत्पत्तिः वर्णिता इति दृष्ट्या अत्र सौन्दर्यं वर्तते, अर्थात् सहृदयानां सन्तोषः भवति इति दृष्ट्या विभावना अलङ्कारः इति उच्यते। विभावना, इयं विभावना षड्विधा। कारणं विना कार्योत्पत्तिः इति प्रथमा विभावना प्रदर्शिता। इदानीं हेतु वैकल्येपि कार्योत्पत्तिः, हेतु मध्ये विकलता वर्तते तथापि कार्योत्पत्तिः, प्रतिबन्धकसत्त्वेपि कार्योत्पत्तिः, अकारणात् कार्योत्पत्तिः, विरुद्धकार्योत्पत्तिः, कार्यात् कारणोत्पत्तिः इति षड्विधा विभावना अत्र उच्यते। तदेव उच्यते। प्रथमा विभावनायाः अपरम् उदाहरणम् इदानीं दीयते। अपीतक्षीबकादम्बम् असंस्मृष्टामलाम्बरम् अप्रसादितसूक्ष्माम्बु जगदासीन् मनोहरम्। पान मार्जन प्रसादन रूप प्रसिद्ध कारण अभावेपि क्षीबत्व अमलत्व सूक्ष्मत्व रूप कार्योत्पत्ति वर्णनात् अत्र विभावनालङ्कारः। कथं तत्र विरोधस्य परिहारः कथम् इति चेत् इदानीं शरत्कालः वर्तते, शरत्समये एवं भवति इति उच्यते। शरत्कालः यदा आगच्छति, युवर् इंटरनेट कनेक्शन इज अनस्टेबल, वये नमः। अत्र किं भवति? अपीत क्षीब कादम्बम् असंस्मृष्टा अमलाम्बरम् अप्रसादित सूक्ष्माम्बु जगदासीन् मनोहरम्। इदानीम् इदं जगत् मनोहरम् आसीत् इति उच्यते। जगत् कथं मनोहरम्? अपीत क्षीब कादम्बम् तदुच्यते। इदानीं क्षीबत्वं कदा आगच्छति? पानेन क्षीबत्वम् आगच्छति। अपीत क्षीब कादम्बम् किम् इदं जगत् इदानीम्? अर्थात् कदम्ब पुष्पेन इदं जगत् इदानीं संस्पृष्टं। क्षीब इति किम्? क्षीबत्वं नाम किं वदामि? आफ्टर् ड्रिंक्स्, अत्र
किञ्चित् व्यत्यासः चित्तविकारः भवति किल तत् क्षीबत्वम् इति उच्यते ड्रिङ्क्स् अनन्तरं किं भवति ऋजुमार्गेण सः पुरुषः न गच्छति एवम् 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 एवं गच्छति ज्ञातं वा रष्या मध्ये तथैव अतः यदा क्षीबत्वं नाम किमुच्यते तस्य किं वक्तव्यं after taking the drinks his mind will become spoiled Mad. Mhm. that is kshibatvam तदेव तत्र किं मनसि कश्चन विकारः आगच्छति पानानन्तरं तदेव उच्यते अपीतक्षीबकादम्बं तदेव उच्यते इदानीं शरत्समये किं भवति इदं जगत् नाम केनापि पुरुषेण मदिरापानं न कृतं मद्यपानं न कृतम् अथापि सहजरूपेण अयं कालः अत्यन्तं समीचीनः वर्तते पानानन्तरं किं कुर्वन्ति पुरुषाः स्त्रियः किं कुर्वन्ति नृत्यादिकं गानादिकं कुर्वन्ति तत्र कारणं किं तत्र पानेन तेषां मनसि कश्चन विकारः जायते तेन विकारेण तेषां स्वाभाविकी प्रज्ञा नष्टा भवति किं कुर्वन्ति नृत्यं कुर्वन्ति गानं गायन्ति किमपि कुर्वन्ति कारणं किं मद्यपानम् अतीव मद्यपानम् इदानीम् उच्यते मद्यपानेन विनापि नृत्यन्ति किमपि स्वेच्छारूपेण नृत्यन्ति गायन्ति एतत् सर्वं कुर्वन्ति इति कारणेन विनापि कार्यस्य उत्पत्तिः अत्र वर्णिता कारणं किं मद्यपानं कृतं वा न कृतम् अथापि इदानीं जनाः विचित्ररूपेण नृत्यन्ति गायन्ति अत्यन्तं सन्तोषम् अनुभवन्ति कुतः इति चेत् अयं शरत्कालः शरत्समयः इदानीं मौसम बहुत अच्छा होता है the climate is very pleasant so that the persons are very happy and they are dancing and singing and do everything that they are doing whatever they want because of the climate sharat samayah अपीत क्षीबकादम्बम् असंस्पृष्ट अमलांबरम तदे उच्यते अंबरम अमलत्वम् अत्र अमलत्वम् आगतम् मलरहितत्वम् अमलांबरम असंवृष्ट अमलांबरम इदानीं अंबरम नाम आकाशः आकाशे यः कोऽपि दोषः नास्ति मलं नास्ति इति उच्यते कुतः अर्थात् सर्वदा किं भवति पूर्णरूपेण चन्द्रस्य दर्शनं न भवति आकाशे चन्द्रः प्रकाशते परन्तु यदि मेघेन आच्छादितो भवति चन्द्रः तर्हि चन्द्रिका न प्रसरति भूमिं प्रति ज्ञातं वा पद्मावती किमुक्तमिति अतः तत्र चन्द्रिका नाम चन्द्रिका कौमुदी ज्योत्स्ना प्रसादस्तु प्रसन्नता इति वर्तते कौमुदी शुभ्रप्रकाशः चन्द्रस्य प्रकाशः इदानीं न आगच्छति कुतः न आगच्छति इदानीं वर्षाकालः वर्षाकाले मेघस्य आच्छादनेन यद्यपि चन्द्रः आकाशे भवति तर्हि परन्तु अस्माकं चन्द्रिका न उपलभ्यते चन्द्रप्रकाशः न उपलभ्यते
एवञ्च आकाशे विद्यमानं मलं किं मेघाच्छादनमेव मेघाः एव इदानीं मलस्य निष्कासनं कथं कुर्वन्ति जनाः स्वगृहे सम्मर्शनेन by taking the what is that broom they will clean their house by the broom. So आकाशे विद्यमानं यत् मलं वर्तते तस्य विना मर्शनेन मर्शनेन तत्र अमलत्वम् आगतम्. मेघानाम् इतः ततः निष्कासनं न कृतम्. किञ्चित् स्वीकृत्य किञ्चित् वस्तु स्वीकृत्य आकाशप्रदेशे मेघाः आसन् तेषां मेघानां निष्कासनं कृत्वा मलस्य निवारणं येन केनापि प्रकारेण न कृतम् इदानीम् अर्थात् न कृतम् अथापि आकाशे अमलत्वं शुभ्रत्वम् आगतम्. वितौट् रीजन् शुभ्रत्वम् इदानीम् आगतम्. कथं मेघाः गताः? यः कोऽपि पुरुषः किमपि ब्रूम् स्वीकृत्य तत् सम्मार्जनी इति उच्यते संस्कृतभाषायां. ब्रूम् इत्यस्य सम्मार्जनीं स्वीकृत्य किम् एवं कृतवान् वा? आकाशप्रदेशं प्रति नैव कृतवान्. अथापि आकाशम् अत्यन्तं स्वच्छं वर्तते. कथं नाम अयं शरत्समयः. शरत्काले किं भवति? आकाशः अत्यन्तं स्वच्छः भवति. आकाशम् अत्यन्तं स्वच्छं भवति. आकाशः आकाशम् इति उभयलिङ्गे आकाशशब्दः वर्तते. आकाशम् इत्यपि वक्तुं शक्यते, आकाशः इत्यपि वक्तुं शक्यते. अतः आकाशं निर्मलं वर्तते. कथं? सम्मार्जनीं स्वीकृत्य यः कोऽपि तत्र मार्जनं न कृतवान्. मार्जनेन विनापि मलस्य निवारणं सञ्जातम्. अतः विना कारणं कार्यं समुत्पन्नम्. अतः इदानीम् अम्बरं शुभ्रं वर्तते. अतः कुतः विरोधस्य परिहारः कथं? सम्मार्जनेन विनापि कथं शुभ्रत्वं निर्मलत्वम् आगतम् इति चेत् अयं शरत्समयः. शरत्काले आकाशं मेघाः आकाशं न आवृण्वन्ति. अतः एवमेव अप्रसादितसूक्ष्माम्बु जगदासीन् मनोहरम् इति वर्तते. एवं सूक्ष्म प्रसादनुरूप अम्बु वर्तते. अम्बु नाम किं? जलं. शरत्काले किं भवति? जलं पुनः अत्यन्तं शुभ्रं भवति. जलस्य निर्मलत्वं कथं क्रियते? किञ्चित् जले निक्षिप्य तत्र निर्मलत्वं सम्पादनीयं भवति. परन्तु शरत्काले पुनः जलम् अत्यन्तं स्वच्छं भवति. सर्वत्र सरोवरेषु कासारेषु स्वच्छं भवति. तदानीं किमपि प्रसादनं दत्तं वा? तत्र अलङ्करणादिकं किमपि कृतं वा? न कृतम्. अथापि तत्र स्वच्छता भवति इति. क्षीबत्व अमलत्व सूक्ष्मत्वम् इति उच्यते. अत्र रूपकार्योत्पत्तिवर्णनात् अत्र विभावनालङ्कारः. एवं चेत् परिहारः कथं क्रियते? कारणं विनापि कथं कार्यं समुत्पन्नम् इति प्रश्ने अयं शरत्समयः. अतः सम्मार्जनेन विनापि आकाशे मेघाः उत्सारिताः उच्चाटिताः इत्यर्थः. द्वितीया विभावनालङ्कारः हेतूनाम् असमग्रत्वे कार्योत्पत्तिश्च सामता. असमग्रहेतुसत्वेपि कार्यं समुत्पन्नम् इति यदि उपवर्ण्यते तर्हि
द्वितीया विभावना अलङ्कारः अस्त्रैः अस्त्रैः अतीक्ष्णकठिनैः जगज्जयति मन्मथः। इदानीं पश्यतु, मन्मथः वर्तते, कामः वर्तते, मदनः, मदनो मन्मथो मारः, प्रद्युम्नो मीनकेतनः, कन्दर्पो दर्पकोऽनङ्गः, कामः पञ्चशरस्मृतः इति वर्तते। कामः पञ्चशरस्मृतः, पञ्चशरः कामः इति उच्यते। सः कामः किं करोति? तत्समीपे शराः वर्तन्ते, बाणाः वर्तन्ते। बाणानां प्रयोगेन अयं कामः मन्मथः जगत् जयति, प्रपञ्चं सः जयति इति उच्यते। परन्तु बाणानां प्रयोगे अन्येषाम् उपरि अस्माकं जयः अवश्यम् उपलभ्यते, समीचीनमेव। परन्तु एते बाणाः अत्र शराः कथं भूताः? तीक्ष्णाः न, निशिताः न। अतः अस्त्रैः अतीक्ष्णकठिनैः, किं काठिन्यं वर्तते वा बाणेषु? नास्ति। तीक्ष्णता वर्तते वा? नास्ति। अथापि तीक्ष्णताविहीनेन काठिन्यरहितेन बाणेन अयं मन्मथः जगत् जयति इति अपूर्णहेतूनां प्रयोगेन, अपूर्णहेतोः सत्वात् कार्यं समुत्पन्नम् इति अत्र उपवर्णितम् इति दृष्ट्या द्वितीया विभावनालङ्कारः। समग्रं कारणं किम् अत्र? इदानीम् अहं बाणस्य प्रयोगम् इदानीं कस्यचित् कञ्चित् पुरुषं प्रति अहं बाणप्रयोगं कृत्वा तस्य हननं करोमि। तत्र हननस्य कारणं किं? बाणः। परन्तु स तु बाणः कथं भवेत्? तीक्ष्णः भवेत्, कठिनः भवेत्, तीक्ष्णः निशितः भवेत्। यदि निशितत्वं नास्ति, काठिन्यं नास्ति, अत्यन्तं मृदु वर्तते, तस्य मृदोः बाणस्य प्रयोगेन अन्यस्य हननं कथं भवति? परन्तु अयं मन्मथः पुष्पाणां बाणस्य, मृदुभूतस्य, काठिन्यरहितस्य, मृदुभूतस्य पुष्पबाणस्य प्रयोगेन समग्रं जगत् जयति। एतत् सत्यमेव इति कारणं विनापि, समग्रकारणं विनापि, अर्थात् परिपूर्णकारणं विनापि कार्यस्य उत्पत्तिः जाता इति अत्र उपवर्णिता वर्तते इति दृष्ट्या अत्र द्वितीया विभावनालङ्कारः तदेव उच्यते। वेर् द एफेक्ट इज प्रोड्यूस्ड व्हेन द कॉज इज deficient in certain aspects, so deficiency is there, it is another variety of vibhavana alankara. Cupid, that means Manmatha, conquers the world with arrows, the arrows which are neither sharp nor hard. So this is the example. Here the arrows are said to be deficient in sharpness and hardness, yet the effect, conquest of the word is produced. So द्वितीय विभावना अलङ्कारः। अस्याः एव अपरम् उदाहरणम् एवं वर्तते। उद्यानमारुतोद्भूताः च्यूतचम्पकरेणवः उदस्रयन्ति पान्थानाम् अस्पृशन्तो विलोचने स्पर्शनक्रियावैकल्येऽपि रेणुभिः बाष्पोद्गमनरूपकार्यजननात् अत्र विभावनालङ्कारः। उद्यानमारुतोद्धूताः च्यूतचम्पकरेणवः उदस्रयन्ति पान्थानाम् अस्पृशन्तो विलोचने इति वर्तते। पान्थानाम् अर्थात् मार्गे गच्छतां पुरुषाणां
चक्षुंषि वर्तन्ते चक्षुः चक्षुषी चक्षुंषि चक्षुषी उभेपि लोचने बाष्पेन परिपूरिते अर्थात लोचनात् लोचनेभ्यः किमागतं जलं स्रवति कदा स्रवति कदाचित् रेणूनां धूलीनां स्पर्शनेन अस्माकं नेत्राणां किं भवति जलमागच्छति कुतः दूसराणां धूलीनां रेणूनां स्पर्शनेन आगच्छति परन्तु इदानीम् अत्र पान्तानां पुनः लोचनेभ्यः बाष्पकणाः पतिताः कुतः इति चेत् तदेव उच्यते उद्यानमारुतोद्भूताः उद्यानमने मारुतेन शीघ्रं तत्र वायुः समागतः तत्र वेगेन वाति इदानीं तेन उद्धूताः तेन कंपिताः च्यूतचम्पकरेणवः च्यूतवृक्षस्य चम्पकवृक्षस्य कंपनेन रेणवः तत्र समागताः परन्तु तेषां रेणूनां संपर्कः मार्गमध्ये गच्छतां पुरुषाणां लोचनानां तत्र रेणूनां संपर्कः नैव समुत्पन्नः अथापि लोचनेभ्यः बाष्पवारी बहिरागतम् एवम् उच्यते अत्र अतः पूर्णरूपेण कारणं नास्ति मारुतोद्धूताः रेणवः समागताः इति उक्तं परन्तु रेणूनां स्पर्शः एतेषां पान्थानां पुनः लोचनानां संपर्कः नैव सञ्जातः अथापि बाष्पवारी समागतम् कुतः इति चेत् तदानीं पान्थानां पुनः विरहेण प्रियतमानां स्मरणेन बाष्पवारी बहिः आगतम् इत्यर्थः अतः पूर्णरूपेण कारणम् अनुक्त्वापि अत्र कार्यं समुत्पन्नम् इति कथनात् अत्र द्वितीया विभावनालङ्कारः तदेव उच्यते अत्र स्पर्शनक्रिया वैकल्येपि स्पर्शनक्रिया नास्ति परन्तु लोचनेभ्यः बाष्पवारी समागमने कारणं किं भवति रेणूनां संपर्कः भवति रेणवः तत्र कारणानि भवन्ति परन्तु रेणवः वर्तन्ते परन्तु संपर्करूप पूर्णरूपकारणं नास्ति अथापि बाष्पवारी समागतम् अतः अन्यासां स्मरणेन एतेषां बाष्पवारी समागतम् इति उच्यते अतः अत्र द्वितीया विभावनालङ्कारः हरये नमः।